ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। अधीतबोधाचरणप्रचारणैः अधीतिबोधाचरणप्रचारणैः दशाश्चतस्रः प्रणयन्नुपाधिभिः दशाश्चतस्रः प्रणयन्नुपाधिभिः दशाश्चतस्रः प्रणयन्नुपाधिभिः चतुर्दशत्वं कृतवान् कुतः स्वयम् चतुर्दशत्वं कृतवान् कुतः स्वयम् चतुर्दशत्वं कृतवान् कुतः स्वयम् न वेद्मि विद्यासु चतुर्दशत्वम् न वेद्मि विद्यासु चतुर्दशत्वम् न वेद्मि विद्यासु चतुर्दशत्वम् चतुर्दशस्त्वयम् बोधाचरणप्रचारणैः दशाः चतस्रः प्रणयन् उपाधिभिः चतुर्दशत्वं कृतवान् कुतः स्वयं न वेद्मि विद्यासु चतुर्दशसु अयम् चतुर्दशसु अयम् అది చతుర్దశ స్వయం చతుర్దశ స్వయం ఓకే ఇక్కడ వేద్మి వచ్చేసరికి క్రియ వేద్మి కిం వేద్మి చతుర్దశత్వం వేద్మి అంటే ఇక్కడ నవేద్మి అనేది పెట్టేసి కృతవాన్ నవేద్మి కృతవాన్ నవేద్మి కుతః కృతవాన్ నవేద్మి కుతః కృతవాన్ నవేద్మి అని పెట్టుకొని కిం కృతవాన్ చతుర్దశత్వం అని వస్తుందా లేకపోతే చతుర్దశత్వం కుతః కృతవాన్ నవేద్మి కుతః కృతవాన్ చతుర్దశత్వం కుతః కృతవాన్ నవేద్మి చతుర్దశసు విద్యాసు అయం వచ్చేసరికి దీనికి విశేషణమా చతుర్దశ అయం కుతః కృతవాన్ నవేద్మి అయం కుతః కృతవాన్ నవేద్మి చతుర్దశసు విద్యాసు చతుర్దశత్వం అయం న కృతవాన్ నవేద్మి అయం కృతవాన్ కుతః కృతవాన్ నవేద్మి అయం కుతః కృతవాన్ నవేద్మి అయం కుతః కృతవాన్ నవేద్మి
प्रणयन् दशाः चतस्रः प्रणयन् दशाः चतस्रः प्रणयन् चतस्रः दशाः प्रणयन् ఓ చతస్రः దశాः ప్రణయన్ అంటే ఇది మల్టిప్లికేషన్ లాగానా దశాహ అంటే ఇక్కడ దశ శబ్దము సంఖ్యావాచకం అయితే దానికి ఇది ఉండదు, అది దశన్ శబ్దం. 10 అనే అర్థంలో అయితే దశన్, అది దశాహ అని అవ్వదు. ఇది దశాహ అనేది దశ అనే శబ్దం, అవస్థ అనే అర్థంలో. అనేది డిఫరెంట్ మీనింగ్. సో చతస్రः దశాः ప్రణయన్. కైః చతస్రः దశాः? అధీతి బోధాచరణ ప్రచారణైః ఉపాధిభిః చతస్రः దశాः ప్రణయన్. చతుర్దశసు విద్యాసు అంటే ఫస్ట్ అదే ఫస్ట్ చెప్పాలి. అంటే అయం చతుర్దశసు విద్యాసు అధీతి బోధాచరణ ప్రచారణైః ఉపాధిభిః చతస్రः దశాः ప్రణయన్ స్వయం చతుర్దశత్వం కుతః కృతవాన్ న వేద్మి. సో ఇక్కడ అయం చతుర్దశసు విద్యాసు అధీతి బోధాచరణ ప్రచారణైః ఉపాధిభిః చతస్రः దశాः ప్రణయన్ చతుర్దశత్వం కుతః కృతవాన్ న వేద్మి. ఇక్కడ స్వయం అనే పదం దేంట్లోకి వస్తుంది? అంటే స్వయం న వేద్మి, స్వయం కృతవాన్, స్వయం చతుర్దశత్వం కుతః కృతవాన్ న వేద్మి. స్వయం చతుర్దశత్వం కుతః కృతవాన్ న వేద్మి. ఇక్కడ ఏం చెప్తున్నారు అంటే అయం నామ నలః చతుర్దశసు విద్యాసు. చతుర్దశ విద్యాః నామ జ్ఞాయంతే వా? చతుర్దశ విద్యాః అంటే కామశాస్త్రంలో అంటే 64 విద్యలేవో అవి వేరు. చతుషష్టి కళాః అది. ఇవేంటి? అంగాని వేదాశ్చత్వారో మీమాంసాన్ న్యాయ విస్తరః పురాణం ధర్మశాస్త్రంచ విద్యా హేతాః చతుర్దశ అనంది. వేదాః చత్వారः షడంగాః షడంగాని దశ మీమాంసా న్యాయః న్యాయశాస్త్రం ధర్మశాస్త్రం పురాణం आहत्य चतुर्दश विद्यास्थानानि. अन्यः अपि कश्चन इदं भवति गणनं भवति, तत्र 18 विद्यास्थानानि इति उच्यते. तत्र भेदः स्यात्. चतुर्दश विद्यास्थानानि इत्यपि अस्ति. तर्हि इदं प्रकृते चतुर्दशसु विद्यासु नाम एतादिषु वेदवेदाङ्गादिषु तेषु अधीति बोध आचरण प्रचारणैः उपाधिभिः. अधीतिः नाम किम्? अध्ययनम्. अधीतिः नाम अध्ययनं. बोधः बोधः नाम अर्थ अवगतिः. अध्ययनम् अर्थबोधः आचरणं यद् अधीतं यद् अध्यापितं अधीतस्य विषयस्य आचरणं, पुटिंग इट इन्टु एक्शन. प्रचारणं नाम तस्य पुनः अध्यापनेन प्रवर्धनं. प्रचारणम् अध्यापनं. तर्हि किं जातम्? अध्ययनम् अर्थावगमः आचरणम् अध्यापनम् इति चतुर्दशसु विद्यासु एतैः उपाधिभिः नाम विशेषणैः अधीति बोध आचरण
प्रचारणात्मकैः उपाधिभिः नाम विशेषणैः चतस्रः दशाः प्रणयन् नाम चतस्रः दशाः दशाः नाम किम् अवस्थाः అంటే प्रत्येकस्याः अपि विद्यायाः चतस्रः अवस्थाः सन्ति नाम किमिति अधीति बोध आचरण प्रचारणमिति अवस्था चतुष्टयं प्रत्येकस्याः अपि विद्यायाः अस्ति प्रत्येकस्याः अपि विद्यायाः अधीति बोध आचरण प्रचारणम् इति अवस्था चतुष्टयं प्रकल्पितवान् चतस्रः दशाः नाम इदं द्वितीया विभक्तौ अस्ति चतस्रः दशाः अवस्थाः प्रणयन् कुर्वन् तर्हि किं जातं प्रत्येकस्याः अपि विद्यायाः चतुर्दशत्वं सम्पादितवान् सः अवगतं वा चतुर्दशत्वं नाम किं चतस्रः दशाः यस्य तत् चतुर्दशः इति भवति इति बहुव्रीहिः अपि कर्तुं शक्यते चतस्रः दशाः यस्य तत् यस्याः तत् चतुर्दशाः इति वा चतुर्दशा इत्यपि वक्तुं शक्यते विद्या चेत् चतुर्दशा एकैकापि विद्या चतुर्दशा सम्पन्ना चतस्रः दशाः प्रणयन् स्वयं चतुर्दशत्वं कुतः कृतवान् नाम किम् अत्र किञ्चित् इदं नाम किं जातम् एतावता चतुर्दश विद्यासु एकैकस्याः अपि विद्यायाः चत्वारः दशाः चेत् किं भवति 14 into 4 14 into 4 कियत् तत्र 56 नाम 56 खलु अपेक्षते नाम 56 खलु भवेत् आहत्य चतुर्दश विद्यानां 56 खलु भवेत् किन्तु तथापि चतस्रः दशाः प्रणयन् स्वयं चतुर्दशत्वं कुतः कृतवान् नाम एतासां विद्यानां चतुर्दशत्वमेव कुतः सम्पादितवान् नाम 14 नाम कथं ते ताः विद्याः चतुर्दशसङ्ख्याकाः एव इतोपि सन्ति सः वस्तुगत्या एकैकस्याः अपि विद्यायाः दशाचतुष्टयं सः प्रकल्पितवान् चेत् तत् किं 56 संख्या खलु सम्पन्ना तथापि ताः विद्याः चतुर्दश एव इति किमर्थं सन्ति इति अहं न वेद्मि अवगतम् इत्युक्ते तत्र मम सन्देहः यथा आगतं तथा हास्यकरं कृतवान् तदेव खलु ओ दशाः इत्युक्ते दश इति संख्या वा इति अर्थे खलु तदेव उच्यते नाम चतुर्दशत्वम् इत्यस्य द्वेधा अर्थः सम्भवति अत्र वस्तुगत्या अत्र तु कथं स्वीकर्तव्यम् इत्युक्तौ किं चतुर्दशानां चतुर्दशत्वं नाम चतुर्दश विद्यानां चतुर्दशत्वं नाम चतुर्दशत्वसङ्ख्या अस्ति तथैव इदानीं पश्यतु चतुर्दश विद्यानां चतुर्दशत्वं नाम दशाचतुष्टयवत्वम् इत्यपि सम्भवति अवगतं वा चतुष्टयं नाम चत्वारः अवस्थाः चतस्रः अवस्थाः तदपि सम्भवति अवगतं वा इदम् अवगतम् चतुर्दशत्वम् इति शब्दस्य चतुर्दशसङ्ख्या इत्यपि अर्थः सम्भवति दशाचतुष्टयवत्वम् इत्यप्यर्थः सम्भवति तर्हि अत्र तु कथं क्रियते वस्तुगत्या अनेन दशाचतुष्टयं सम्पादितम् एकैकस्याः अपि विद्यायाः तर्हि विद्यानां वस्तुगत्या 56 एव स्यात् तथापि किं चतुर्दशसङ्ख्याकत्वमेव तासां विद्यानां कृतवान् इति अहं न वेद्मि अहं न जानामि इति अत्र किञ्चिदिव इदं चमत्कारेण उच्यते तर्हि अनेन किं ज्ञायते इत्युक्तौ एकं तु अस्ति नलः चतुर्दशविद्यासु सः प्रवीणः तावदेव न अधीति बोध आचरण प्रचारणैः इत्यनेन किं जातं सः चतुर्दशविद्यानाम् अध्ययनं कृतवान् तस्य अर्थावबोधः तेन जातः तासु विद्यासु
यद्यत् पाठितं तस्य सर्वस्यापि प्रायः क्रियान्वयनं करोति। अनन्तरं प्रचारणमित्यनेन अध्यापनं खलु, तर्हि नलस्तु क्षत्रियः, क्षत्रियस्य अध्यापने अधिकारः नास्ति, क्षत्रियस्य अध्ययने एव अधिकारः, ब्राह्मणस्य एव अध्यापने अधिकारः इति एकः पक्षः भवति। तर्हि कथम् अनेन अध्यापनं क्रियते इति अत्र उच्यते इत्युक्तौ सः अध्यापनं कारयति इति। नाम he was facilitating teaching, he was not himself teaching. अवगतम् इत्येवं रूपेण इति अत्र वक्तुं शक्यते इति। अत्र प्रथममस्ति अधीतिबोधाचरणप्रचारणैः द्वन्द्वं भवति खलु। अधीतिः बोधा, अधीतिः च बोधा च बोधश्च आचरणञ्च आचरणम् एव खलु। आचरणञ्च प्रचारणञ्च आचरणञ्च प्रचारश्च प्रचारश्च अधीति बोधाचरण प्रचाराः तैः प्रचारणैः। तत्र प्रचारः वा प्रचारणं वा प्रचारणः वा? प्रचारणम् इत्येव स्यात्, करेक्ट्। प्रचारणानि तैः। अधीतिश्च बोधश्च आचरणञ्च प्रचारणञ्च अधीतिबोधाचरणप्रचारणानि तैः इति वक्तव्यम्। प्रचारणानि तैः अधीतिबोधाचरणप्रचारणैः। चतुर्दशत्वम्। तत्र चतुर्दश इति संख्याम् उपयुज्य त्वम् इति तत्र प्रत्ययः विरोधाभासद्वयम् अपि कथं सम्भवति इति। नाम विरोधाभासः नाम चतुर्दशानां चतुरावृत्तौ षट्पञ्चाशत्वात् कथं चतुर्दशत्वम् इति विरोधाभासः खलु। चतुर्दशानां नाम गुणः यदि क्रियते, नाम मल्टिप्लिकेशन् यदि क्रियते, तर्हि षट्पञ्चाशत्वं खलु आगच्छति इति चेत् तथा न। प्रकृते चतस्रः दशाः यस्याः ताः चतुर्दशाः तत्त्वं, तस्य भावः चतुर्दशत्वम् इति इत्यनेन तत्र परिहारः क्रियते इति उच्यते। नाम किम् इति स्त्रियाः अत्र एतेन एतद् भवति वा इत्युक्ते चत्वारः दशाः चतस्रः दशाः यासां ताः चतुर्दशाः तत्र त्वप्रत्ययः तासां भावः चतुर्दशात्वं चतुर्दशत्वं। वस्तुगत्या अत्र चतुर्दशात्वम् इति स्यात्। दशा इति शब्दः स्त्रीलिङ्गे अस्ति खलु। तर्हि तत्र क्रियते चेदपि चतुर्दशाः एव विद्याः, तर्हि तासां भावः चतुर्दशात्वं स्यात्। चतुर्दशत्वं कथम् इति चेत् त्वतलोः गुणवचनस्य इति पुंवद्भावो वक्तव्यः इति स्त्रियाः पुंवद्भावः इति पुंवद्भावः। पुंवद्भावे सति तत्र दीर्घस्य ह्रस्वत्वं भवति, दीर्घस्य लोपो भवति इत्यनेन चतुर्दशत्वं सिद्ध्यति। अवगतम्। विद्यासु चतुर्दशसु तत् संख्या एव अयम्। अत्र वेद्मि इति पदस्य विद धातोः वेत्सि वित्थः वित्था वेद्मि विद्वः विद्मः। अस्तु, वेद्मि विद्मः विद्मः विद्वः विद्मः। प्रणयन् अपि एतत् तकारान्तशब्दः प्रणयति
प्रणयति प्रणयन् प्रणयति इति प्रणयन् अर्थः कः तत्र? कुर्वन् इत्यर्थः प्रकृते। वस्तुगत्या प्रणयन् इति शब्दस्य नीयमानः नयति इत्यस्मिन् अर्थे भवति। प्रणयनं नाम लेखनम् इत्यपि अस्ति। अस्तु। एकवारं श्लोकं पठतु। अधीतिबोधाचरणप्रचारणैः दशाश्चतस्रः प्रणयन्नुपाधिभिः चतुर्दशत्वं कृतवान् कुतः स्वयं न वेद्मि विद्यासु चतुर्दशस्वयम्।